श्रीपञ्चायुधस्तो सुदर्शन स्फुरसहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशिविष्णोः चक्रं सदाहं शरणं प्रपद्ये शङ्ख अथवा पाञ्चजन्या विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां खड्ग रक्षोऽसुराणां कटिणोग्रकण्ठं छेदक्षरक्षोणितदिग्दारं तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये शार्ग अथवा पिल्लुबाणा यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्या शनि सदाहं प्रपद्ये। शनिर्षी सगधासि सगधासिशार्गं पीताम्बरं कौस्तुभवत्सचिह्नं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये इति श्रीपञ्चायुधस्तोत्र सम्पूर्णम्